ओम नमो अरिहंताणं ओम नमो सिद्धाणं ओम नमो आयर्याणं ओम नमो वज्रायाणं नमो लोके सर्वसाहुणं एषो पञ्चनमोक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् ओम नमो अरिहंताणं ओम नमो सिद्धाणं ओम नमो आयर्याणं ओम नमो वज्रायाणं नमो लोके सर्वसाहुणं एषो पञ्चनमोक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् ओम नमो अरिहंताणं ओम नमो सिद्धाणं ओम नमो आयर्याणं ओम नमो वज्रायाणं नमो लोके सर्वसाहुणं एषो पञ्चनमोक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् ओम नमो अरिहंताणं ओम नमो सिद्धाणं ओम नमो आयर्याणं ओम नमो वज्रायाणं नमो लोके सर्वसाहुणं एषो पञ्चनमोक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् ओम नमो अरिहंताणं ओम नमो सिद्धाणं ओम नमो आयर्याणं ओम नमो वज्रायाणं नमो लोके सर्वसाहुणं एषो पञ्चनमोक्कारो सर्वपावपणासनो मंगलानं च सर्वेषां परमं हवै मंगलम् ओम नमो अरिहंताणं ओम नमो सिद्धाणं ओम नमो आयर्याणं ओम नमो वज्रायाणं नमो लोके सर्वसाहुणं एषो पञ्चनमोक्कारो सर्वपावपणासनो
अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परमः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परमः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परमः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ
मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं
सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च
सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौ
सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चममुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवे
परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं
नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायर्याणम् ॐ नमो वज्रायाणम् नमो
विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो वरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो
विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम्
विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लो विसवसाहुणम्
सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावपणासनो मङ्गलाणं च सौवेसिं परममः वै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोविसवसाहुणम् एषो पञ्चनमुक्कारो सौवपावः पणासनो मङ्गलाणं च सौवे
परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावः पणासनो मङ्गलाणं च सौवेसिं परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्चनमुक्कारो सर्वपावपणासनो मङ्गलाणं च सौवेसिं परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो वज्रायाणम् नमो लोभि सर्वसाहुणम् एषो पञ्च
वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम् ॐ नमो वज्रायाणम् नमो लोके सर्वसाहुणम् एषो पञ्चनमोक्कारो सर्वपावपणासनो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् ॐ नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो वायरियाणम्
नमो मङ्गलाणं च सर्वेसिं परममः वै मङ्गलम् परममः वै मङ्गलम् परममः वै मङ्गलम्।